श्री श्रीवाराही देवी अष्टोत्तरशतनामावळि ॐ नमो वराहवदनायै नमः ॐ नमो वाराह्यै नमः ॐ वररूपिण्यै नमः ॐ क्रोधनानायै नमः ॐ कोलमुख्यै नमः ॐ जगदम्बायै नमः ॐ तरुण्यै नमः ॐ विश्वेश्वर्यै नमः ॐ शङ्खिन्यै नमः ॐ चक्रिन्यै नमः ॐ खड्गशूलदहस्ताय नमः ॐ मुसलधारिण्यै नमः ॐ हलसकादिसमायुक्ताय नमः ॐ भक्तनामभयप्रदाय नमः ॐ इष्टाददायिन्यै नमः ॐ घोराय नमः ॐ महाघोराय नमः ॐ महामायायै नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्यै नमः ॐ अण्डे अण्डिन्यै नमः ॐ रुण्डे रुण्डिन्यै नमः ॐ जम्बे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः ॐ देव्येश्यै नमः ॐ शत्रुनाशिन्यै नमः ॐ अष्टभुजायै नमः ॐ चतुर्हस्तायै नमः ॐ उन्नतभैरवाङ्गस्ताय नमः ॐ कपिलालोचनायै नमः ॐ पञ्चम्यै नमः ॐ लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ अङ्गनादिप्रतिकाशायै नमः ॐ सिंहरुद्रायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नील्यै नमः ॐ इन्दीवरसन्निभायै नमः ॐ कणस्थानसमोपेताय नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोप्रदवर्णाशिन्यै नमः ॐ सगुणायै नमः ॐ निष्कलायै नमः ओं विद्याय नम नमः ओम विश्वशंक नम ओं महारूपा नम् ओम महेन्द्रिताय नम ओम विश्वव्यान्य नम ओम दिव्य नम ओम पशूनाम भयकारिण्य नम ओम कालिकाय नम ओम भयदा नम ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णाङ्गायै नमः ॐ परमेश्वरवल्लभायै नमः ॐ सुधायै नमः ॐ सुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरधायै नमः ॐ स्वरूपिण्यै नमः ॐ सुरानामभयप्रदाय नमः ॐ वराहदेहसम् संवृताय नमः ॐ श्रोणीवारालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्याय नमः ॐ शुभदाय नमः ॐ शुभवारिण्यै नमः ॐ शत्रूणां वाग्दम्भनकारिण्यै नमः ॐ कटिस्तम्भनकारिण्यै नमः ॐ मतिस्तम्भनकारिण्यै नमः ॐ साक्षीस्तम्भनकारिण्यै नमः ॐ मूकस्तम्भिन्यै नमः ॐ जिह्वास्तम्भिन्यै नमः ॐ दुष्टानां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ शर्वशत्रुक्षयकाराय नमः ॐ शत्रुसाधनकारिण्यै नमः ॐ शत्रुविद्वेषणकारिण्यै नमः ॐ भैरवीप्रियायै नमः ॐ मन्त्रात्मिकाय नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकाय नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कारिण्यै नमः ॐ चिन्तितार्थप्रधायिन्यै नमः ॐ भक्तालक्ष्मीविनासिन्यै नमः ॐ सम्प्रद्रधाय नमः ॐ सौख्यकारिण्यै नमः ॐ बहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ ग्रौं भगवत्यै नमो नमः ॐ ॐश्वर्यै नमः ॐ सर्वाराध्याय नमः ॐ सर्वमयायै नमः ॐ सर्वलोकात्मिकायै नमः ॐ महिषनाशिन्यै नमः ॐ बृहद्वाराह्यय नमः